सुप्रभातं। तर्कभाषाकक्षां प्रति सर्वेषां हार्दं स्वागतम्। आरम्भे मङ्गलश्लोकं वदामः। बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेषा। ह्यः अस्माभिः अन्यतासिद्ध इति विषये किञ्चित् अवगतं। तस्मात् पूर्वं आरम्भे प्रथमः विषयः प्रमाणम् इति स्वीकृतः। प्रमाणं नाम किम् इति व्याख्यानम् आरब्धं। प्रमाकरणं प्रमाणम् इति। प्रमाकरणम् इति प्रमाणस्य लक्षणम् उक्तम्। अत्र प्रमा नाम का इति प्रश्ने उक्तं यथार्थ अनुभवः प्रमा इति। तदनन्तरं करणं नाम किमिति प्रश्नः स्वीकृतः। प्रमाकरणं प्रमाणम् इति पदद्वयमपि व्याख्यातं। तदनन्तरं पुनः तत्र प्रश्नः उत्पन्नः, साधकं कारणमिति पर्यायपदं किं कारणमिति न ज्ञायते इति। तदा कारणस्य लक्षणम् उक्तं। यस्य कार्यात् पूर्वभावः नियतः यस्य कार्यात् पूर्वभावः नियतः अनन्यथा सिद्धश्च तत् कारणम् इति लक्षणम् उक्तं कारणस्य। यथा तन्तु वेमादिकं पटस्य इति तत्र उदाहरणं दत्तम्। तत्र वेम इति पदम् उक्तम्। अत्र यदि भवन्तः चित्रं द्रष्टुमर्हन्ति, अयं वेमः इति उच्यते। यत्र तन्तवः निर्मीयन्ते तत् साधनं वेम इति उच्यते। तन्तुः नाम प्रसिद्धः एव अस्ति। लघु लघु रज्जवः ये भवन्ति एते सर्वे तन्तवः इति उच्यन्ते। अयं समग्रः यः भवति अयं वेमः इति व्यवह्रियते। तदेव अत्र उक्तं तन्तु वेमादिकं पटस्य इति। तन्तुः अपि तत्र कारणं, वेम अपि कारणं भवति। कारणं बहुविधमस्ति। तस्य विषये अग्रे सः एव ग्रन्थकारः वदिष्यति। तत्र कारणस्य लक्षणकथनावसरे रासपः अपि कारणं भवितुमर्हति, तस्यापि पूर्वभावः अस्ति इत्यादि आक्षेपं कृत्वा सः नियतः नास्ति। नियत पूर्ववृत्तित्वं भवेत्, अनन्यथा सिद्धं भवेत्, तदेव कारणम् इति उक्तम्।
तन्तुरूपमपि नियतमस्ति एव खलु पूर्वम् इति पुनः प्रश्नः स्वीकृतः। किन्तु अन्यथा सिद्धः तन्तुरूपं पटरूपं प्रति कारणम् इत्यतः तन्तुरूपं तत्र कारणं स्वीकर्तुं न शक्यते इति उक्तम्। तदनन्तरम् अन्यथा सिद्धः इति विषयः स्वीकृतः। अन्यथा सिद्धः पञ्चविधः इति तत्र उदाहरणपूर्वकं दर्शितम्। पञ्च अन्यथा सिद्धाः उक्ताः। येन सह पूर्वभावः कारणमादाय वा यस्य अन्यं प्रति पूर्वभावे ज्ञाते यत्पूर्वभावविज्ञानं जनकं प्रति पूर्ववर्तिताम् अपरिज्ञाय न यस्य विद्यते अतिरिक्तमथापि यद्भवेत् नियतावश्यकपूर्वभाविनः एते पञ्च अन्यथा सिद्धाः इति। तन्नाम दण्डत्वं, दण्डरूपम्, आकाशः, कुलालजनकः, रासपः इति पञ्च अन्यथा सिद्धाः उक्ताः। तदनन्तरं पुनः प्रश्नं स्वीकृत्य समाधत्ते। यत्तु कश्चिदाह कार्यकृत अन्वयव्यतिरेकी कारणमिति तदयुक्तं नित्यविभूनां कालतो देशतश्च व्यतिरेक असम्भवेन अकारणत्वप्रसङ्गात्। अत्र केचन नैयायिकाः, केचन मीमांसकाः, केचन बौद्धाश्च एतद् लक्षणं स्वीकुर्वन्ति। कार्यकृत अन्वयव्यतिरेकी कारणम् इति पदद्वयं स्वीकृतम्, अन्वयः व्यतिरेकश्च इति। अन्वयः नाम व्यतिरेकः इत्यस्य अभावः इत्यर्थः, अन्वयः इत्यस्य सत्त्वम् इत्यर्थः, नाम पदार्थः अस्ति इति अर्थः। उदाहरणार्थं तन्तुः, तत्र कार्यकारणभावः अस्माभिः स्वीकरणीयः। कार्यकृत अन्वयव्यतिरेकी कारणम् इति एतद् लक्षणं तैः उक्तं कैश्चित् मीमांसकैः बौद्धैश्च। तस्मात् पूर्वम् अस्माभिः अन्वयः व्यतिरेकः नाम कः इति ज्ञातव्यम्। अन्वयः नाम तत्सत्त्वे तत्सत्त्वम् इति वक्तुं शक्नुमः। व्यतिरेकः नाम अभावः, तदभावे तदभावः इति। तन्तुसत्त्वे पटसत्त्वम् इति अन्वयः, अन्वयसहचारः इति उच्यते। तन्तु अभावे घटाभावः इति। यदि कारणं नास्ति, तन्तुः तत्र कारणं, तर्हि कार्यमपि नोत्पद्यते, पटः अपि नोत्पद्यते। कारणमस्ति चेत्, तन्तवः सन्ति चेत् पटः उत्पद्यते। तत्र एतत् आक्षेपरूपेण पूर्वपक्षीयैः एतत् लक्षणम् उक्तं, कार्यकृत अन्वयव्यतिरेकी कारणम् इति। तदयुक्तं। किमर्थमयुक्तम्? एतत् लक्षणं तत्रापि सङ्गच्छते खलु। कार्यं नाम तन्तुः, कार्य अनुकृत अन्वयव्यतिरेकी। कार्यं तन्तुः, कार्यः पटः, तत्कृत अन्वयव्यतिरेकी नाम यदि तन्तुः अस्ति नाम कार्यकृत अन्वयव्यतिरेकी कारणं। कारणं तन्तुः, तस्य अन्वये सति तन्तवः सन्ति चेत् कार्यं पटरूपकार्यम् उत्पद्यते। व्यतिरेकः अभावः अस्ति चेत् कार्यं नोत्पद्यते।
इति लक्षणम् अत्रापि सङ्गच्छते खलु इति पूर्वपक्षः तैः क्रियते। तदा तस्य समाधानम् उक्तं, नित्यविभूनां कालतो देशतश्च व्यतिरेक असम्भवेन अकारणत्वप्रसङ्गात्। नित्यपदार्थाः केचन भवन्ति, यथा कालः देशः इत्यादयः पदार्थाः ते सर्वदापि भवन्ति नित्यपदार्थाः। तथैव नित्याः इत्यनेन परमाणवः अपि स्वीकर्तुं शक्याः। विभुपदार्थाः इति, विभुः इत्यस्य सर्वत्र व्याप्ताः इति सामान्यतः अर्थः स्वीकर्तुं शक्यते। यथा देशः कालः इत्यादि सर्वदा सर्वत्र भवन्ति। तेषां व्यतिरेक असम्भवेन, तेषाम् अभावः वक्तुं न शक्यते कदापि। अतः कार्यकृत अन्वयव्यतिरेकि कारणम् इति कारणस्य लक्षणं वक्तुं न शक्यते। इदानीं तन्तुपटविषये वयं वक्तुं शक्नुमः। तन्तुः अस्ति चेत् पटः उत्पद्यते, तन्तुः नास्ति चेत् पटः नोत्पद्यते इति नास्ति इति वक्तुं शक्नुमः। किन्तु देशः कालः अथवा आकाशः इत्यादीनां नास्ति इति नाम व्यतिरेकः तत्र वक्तुं न शक्यते। व्यतिरेक असम्भवेन अकारणत्वप्रसङ्गात्। नित्यपदार्थानां विभुपदार्थानां च परमाणुः नित्यः अस्ति, सः अग्रिमद्युणुकादीनां कारणं भवति। द्युणुकं नाम द्वौ परमाणु। तथा यदि वयम् एतद् लक्षणं स्वीकुर्मः कार्यकृत अन्वयव्यतिरेकी इति, तदा येषाम् अभावं वयं वक्तुं न शक्नुमः तादृशपदार्थानां कालः देशः इत्यादीनाम् अथवा विभुपदार्थानां नित्यपदार्थानां च व्यतिरेक असम्भवेन अभावः एव वक्तुं न शक्यते इत्यनेन अकारणत्वप्रसङ्गात्। तानि कारणानि न इति अस्माभिः वक्तव्यम् आपतेत्। तानि तु कारणानि भवन्ति। अतः कार्यकृत अन्वयव्यतिरेकि कारणम् इति लक्षणम् अयुक्तं। किं तर्हि लक्षणम् इति चेत् अस्माभिः पूर्वोक्तं लक्षणं स्मरणीयम्। यस्य कार्यात् पूर्वभावः नियतः अनन्यथा सिद्धश्च तत् कारणम् इति। यथा तन्तुवेमादिकं पटस्य, एतत् कारणलक्षणं सामान्यलक्षणम् उक्तम्। अग्रे कारणं त्रिविधम् इत्यादि अग्रे वदत्येव, तदा इतोपि स्पष्टं भवति। सामान्यतः एतत् कारणलक्षणम् उक्तं। कार्यात् पूर्वभावः नियतः पूर्वभावः अनन्यथा सिद्धश्च यः भवति यद्भवति तत् कारणम् इति उच्यते। उदाहरणं तन्तुः कारणं, वेम कारणं, कस्य कृते? पटस्य इति कारणसामान्यलक्षणम् अत्र उक्तम्। ततः अग्रे सः इदानीं कारणस्य त्रिधा विभागं करोति। तच्च कारणं त्रिविधं, समवायि असमवायि निमित्तभेदात्। कारणं त्रिविधं भवति। समवायि कारणम्, असमवायि कारणं, निमित्तकारणम् इति। यत् पूर्वमुक्तं नियतपूर्ववृत्ति अनन्यथा सिद्धमिति, तत्तु कारणस्य सामान्यलक्षणं। तत्कारणं त्रिविधं भवति। एकैकम् उदाहरणं यदा स्वीकुर्मः स्पष्टं भवति। समवायिकारणम्, असमवायिकारणं, निमित्तकारणमिति कारणं त्रिविधं। तत्र समवायिकारणस्य लक्षणं प्रथमं वदति।
यत् समवेतं कार्यम् उत्पद्यते तत् समवायिकारणम्। तत्र समवेतम् इति पदं प्रयुक्तं, तस्य अर्थः समवायसम्बन्धेन विद्यमानमिति। समवायसम्बन्धः नाम कः इति अग्रिम पुटे एव तस्य व्याख्यानं स्वयं सः करोति। समवायः नाम कः इति तदा स्पष्टं भवति। अत्र सामान्यतः इदानीं पठामः। यत् समवेतं कार्यम् उत्पद्यते तत् समवायिकारणम्। यत् समवेतम् इति उक्तं। वयम् उदाहरणं तु स्पष्टं जानीमः। यथा तन्तवः पटस्य समवायिकारणं। तन्तुः पटस्य समवायिकारणं। तन्तवः बहुवचनमस्ति। तन्तवः सर्वे मिलित्वा एव पटाः भवन्ति खलु। अतः तन्तुः पटस्य समवायिकारणम्। केवलं 10 तन्तवः पृथक् स्थापिताः चेत् पटः न भवति। तन्तूनां परस्परं संयोगः यदा भवति तन्तुष्वेव पटः समवेतः जायते। न्यायमते तन्तुषु पटः उत्पद्यते, जायते। कथं जायते? समवेतः, समवायसम्बन्धेन जायते, उत्पद्यते। समवायसम्बन्धः नाम कः इति अचिरादेव सः वदिष्यति। तन्तुष्वेव पटः समवेतः जायते, न तुर्यादिषु। तुरी इत्यपि एकं पदमत्र प्रयुक्तम्। एषा तुरी इति उच्यते। एतस्य उपयोगः वस्त्रवयनकाले तन्तुवायैः क्रियते। तदेव सः वदति, तन्तुष्वेव पटः समवेतः जायते, न तुर्यादिषु। तुर्यादिषु पटः नोत्पद्यते। यद्यपि तुरी तत्र तुर्याः उपयोगेन पटस्य उत्पत्तिः भवति, किन्तु तुर्यादिषु पटः नोत्पद्यते। तन्तुष्वेव पटः उत्पद्यते, समवेतः जायते, उत्पद्यते। अतः तन्तवः पटस्य समवायिकारणम्। समवायिकारणम् इत्यस्य लक्षणम् उक्तं। यत् समवेतं कार्यम् उत्पद्यते तत् समवायिकारणं। कार्यम् अत्र पटः कार्यं। पटः उत्पद्यते तन्तुषु। तन्तुषु उत्पद्यते जायते इत्यतः तत् समवायिकारणं। तदेव सः वदति, समवेतः जायते। समवायः नाम कः इति अनुपदमेव स्पष्टीभविष्यति। एतावदत्र इदानीं ज्ञातव्यं। समवायिकारणम् इत्यस्य लक्षणं यत् समवेतं कार्यम् उत्पद्यते तत् समवायिकारणम्। यथा तन्तवः पटस्य समवायिकारणम्। तत्र पूर्वपक्षी पुनः आक्षिपति, ननु तन्तुसम्बन्धः इव तुर्यादिसम्बन्धोऽपि पटस्य विद्यते। तत् कथं तन्तुष्वेव समवेतः पटः जायते, न तु तुर्यादिषु इति छात्रः कश्चन पृच्छति। भवद्भिः अत्र उक्तं तन्तुषु पटः जायते इति। तत्र तन्तुसम्बन्धः पटस्य अस्ति। तन्तवः सर्वे मिलित्वा पटः उत्पन्नः। तथैव तुर्यादिसम्बन्धः अपि पटस्य विद्यते खलु। तुरी उपयुज्यते तन्तुवायेन। तुरीम् उपयुज्यैव पटः उत्पाद्यते तन्तुवायेन। अतः तन्तुसम्बन्धः यथा अस्ति
पटस्य तुर्यादिसम्बन्धः अपि अस्ति खलु। सम्बन्धः अस्ति इत्यतः किमर्थं भवन्तः तन्तुषु पटः समवेतः जायते इति वदन्ति, तुर्यादिषु किमर्थं न इति प्रश्नं करोति। तदा सः समाधानं कथयति, सत्यं द्विविधः सम्बन्धः। भवता उक्तं सम्बन्धः अस्ति इति, सम्बन्धः अस्ति इति सत्यं, किन्तु सम्बन्धः द्विविधः उच्यते, संयोगः समवायश्च। तत्र अयुतसिद्धयोः सम्बन्धः समवायः। अत्र समवायस्य लक्षणं वदन् अस्ति। अयुतसिद्धयोः सम्बन्धः समवायः। समवायः नाम कः? अयुतसिद्धयोः सम्बन्धः समवायः। अन्ययोस्तु संयोगः एव। समवायः नाम अयुतसिद्धयोः सम्बन्धः। अयुतसिद्धौ नाम कौ इत्यपि सः इदानीमेव वदति, अग्रिमपुटे सः विषयः अस्ति। समवायस्य लक्षणमत्र वदति, अयुतसिद्धयोः सम्बन्धः समवायः। अन्ययोस्तु संयोगः एव। यत्र समवायः इति न भवति तत्र संयोगसम्बन्धः एव। अतः तुर्याः पटस्य च संयोगसम्बन्धः एव, तत्र समवायसम्बन्धः न भवति। किमर्थं समवायसम्बन्धः न भवति? समवायसम्बन्धः कीदृशः? अयुतसिद्धयोः सम्बन्धः एव समवायः। यथा तन्तुः पटः, तयोः समवायसम्बन्धः अस्ति। कयोः समवायसम्बन्धः इति सः इदानीमेव अग्रिमे पुटे अत्र वदति। कौ पुनः अयुतसिद्धौ? तस्य लक्षणम् इदानीं वदति, ययोः मध्ये एकम् अविनश्यत् अपराश्रितमेव अवतिष्ठते तौ अयुतसिद्धौ। तस्य श्लोकः अपि उक्तः अस्ति, तावेव अयुतसिद्धौ द्वौ विज्ञातव्यौ ययोर्द्वयोः अनश्यत् एकम् अपराश्रितमेव अवतिष्ठते इति। अयुतसिद्धं नाम किमिति अत्र लक्षणम् उक्तम्। ययोः मध्ये एकम् अविनश्यत् अपराश्रितमेव अवतिष्ठते तौ अयुतसिद्धौ। उदाहरणं यदि वयं स्वीकुर्मः, तन्तुः पटः इति उदाहरणं। ययोः मध्ये, तन्तुपटयोः मध्ये एकम् अविनश्यत् अपराश्रितमेव अवतिष्ठते। अविनश्यत् इत्यस्य नाशपर्यन्तम् इत्यर्थः। पटस्य नाशपर्यन्तं पटः तन्तु आश्रित एव अवतिष्ठते। अतः एतौ तन्तुपटौ अयुतसिद्धौ। तत्र पञ्चविध समवायसम्बन्धः पञ्चानां भवति इति सः वदति। अत्र पूर्वं तेन किम् उक्तम्? अयुतसिद्धयोः सम्बन्धः समवायः। अयुतसिद्धौ कौ इति प्रश्ने सति तस्य लक्षणम् उक्तं, ययोः मध्ये एकम् अविनश्यत् अपराश्रितमेव अवतिष्ठते तौ अयुतसिद्धौ। उदाहरणं तन्तुः पटः इति एकम् उदाहरणं। पञ्चविध अयुतसिद्धत्वं सम्भवति। तदेव सः इदानीं कथयति। अवयव अवयविनौ, गुण गुणिनौ, क्रिया क्रियावन्तौ, जाति व्यक्ति विशेष नित्यद्रव्ये च इति। एवं पञ्चविधः समवायसम्बन्धः भवितुमर्हति। अनन्तरं पञ्चविधः इत्यपेक्षया
समवायः पञ्चधा वक्तुं शक्यते। अवयव अवयविनोः समवायसम्बन्धः, गुणगुणिनोः समवायसम्बन्धः, क्रिया क्रियावतोः समवायसम्बन्धः, जातिव्यक्त्योः समवायसम्बन्धः, विशेषनित्यद्रव्ययोः समवायसम्बन्धः इति वक्तुं शक्यते। एतौ अत्र पञ्चविधं यदुक्तम्, एतौ अवयव अवयविनौ, गुणगुणिनौ, क्रिया क्रियावन्तौ, जातिव्यक्ति, विशेषनित्यद्रव्ये इति यत् पञ्चानां गुच्छमस्ति, तौ अयुतसिद्धौ नाम अवयव अवयविनौ अयुतसिद्धौ, गुणगुणिनौ अयुतसिद्धौ, क्रिया क्रियावन्तौ अयुतसिद्धौ, जातिव्यक्ति अयुतसिद्धे, विशेषनित्यद्रव्ये अयुतसिद्धे। लक्षणं किम् उक्तम्? एकम् अविनश्यत् अपराश्रितमेव अवतिष्ठते, नाम परस्परं नाशपर्यन्तं मिलित्वा एव तिष्ठतः। अवयव्यादयः हि प्रथमं तत्र स्वीकरोति अवयव अवयविनौ इति। तत्र पटः इति अवयवी, अवयवः अस्य अस्ति इति अवयवी। अवयवः तु प्रसिद्धः एव, तन्तुः अवयवः, पटः अवयवी, तयोः समवायसम्बन्धः। अवयव्यादयो हि अवयवी इत्यादयः यथाक्रमम् अवयवाद्याश्रिताः एव अवतिष्ठन्ते अविनश्यन्तः। पटः सर्वदापि तन्तु आश्रितः एव तिष्ठते, यथाक्रमम् इति वदति। अवयव्यादयः इत्युक्तम्। अवयव्यादयः इत्यनेन गुणगुणिनौ, क्रियाक्रियावन्तौ, जातिव्यक्ति सर्वेपि एते सर्वे स्वीकरणीयाः विशेषनित्यद्रव्ये। एते अवयव्यादयः यथाक्रमम् अवयवाद्याश्रिता एव अवतिष्ठन्ते अविनश्यन्तः नाशपर्यन्तम्। कथं सः अत्र वदति इत्युक्ते, अवयवी नाशपर्यन्तम् अवयव आश्रितः एव अवतिष्ठते, गुणी नाशपर्यन्तं गुणाश्रितः एव अवतिष्ठते, क्रियावान् नाशपर्यन्तं क्रियाश्रित एव अवतिष्ठते, व्यक्तिः नाशपर्यन्तं जात्याश्रितः एव अवतिष्ठते, नित्यद्रव्यं नाम परमाणुः इत्यादयः नाशपर्यन्तं विशेष आश्रित एव अवतिष्ठते। अत्र विशेषः इति कश्चन नूतनः पदार्थः तैः स्वीकृतः, तथा अग्रे पाठेषु स्पष्टीभविष्यति। एते अवयव्यादयः हि, अवयव्यादयः इत्यनेन अवयवी, गुणी, क्रियावान्, व्यक्तिः, नित्यद्रव्यम्। यथाक्रमम् अवयवाद्याश्रिता एव, अवयवाश्रितः, गुणाश्रितः, क्रियाश्रितः, जात्याश्रितः, विशेषाश्रितश्च अवतिष्ठन्ते। एते सर्वेपि अवतिष्ठन्ते अविनश्यन्तः नाशपर्यन्तम्। विनश्यदवस्था तु अनाश्रिता एव अवतिष्ठन्ते अवयव्यादयः। यथा तन्तुनाशे सति पटः, तन्तुनाशे सति पटः अपि नश्यति। अवयव अवयविनौ इति विषये तन्तुः अवयवः, अवयवी पटः। तन्तुनाशे सति यदि तन्तूनां नाशः क्रियते, पटः अपि नश्यति। अथवा आश्रयनाशे सति गुणः। अत्र गुणः इति पदं प्रयुक्तम्। गुणः नाम कः इति अस्माभिः ज्ञातव्यम्। अस्मिन् पुस्तके
द्विनवत्युत्तर-एकशततमं पृष्ठम् अस्मिन् पुस्तके गुणाः तत्र उक्ताः। गुणाः नाम के इति अस्माभिः ज्ञातव्यं। यथा वयं समवायसम्बन्धं यदि वयं ज्ञातुम् इच्छामः, गुणः गुणी इति तत्र उच्यते। तर्हि गुणः नाम कः इत्यपि अस्माभिः ज्ञातव्यम्। अथ गुणाः उच्यन्ते। एते सर्वेपि 24 गुणाः। रूपरसगन्धस्पर्शसङ्ख्यापरिमाण पृथक्त्व संयोग विभाग परत्व अपरत्व गुरुत्व द्रवत्व स्नेह शब्द बुद्धि सुख दुःख इच्छा द्वेष प्रयत्न धर्म अधर्म संस्कार भेदात् 24 इति एते गुणाः उक्ताः। तत्र एतद्विषये अग्रे तु पठामः एव। सामान्यतः यदि अवगन्तव्यं, रूपम् इति अस्ति। रूपं नाम वर्णः, सः कश्चन गुणः। एतेषु 24 गुणेषु सः अपि अन्तर्भूतः। तथैव रसः, गन्धः, स्पर्शः इत्यादयः। अस्माकम् इदानीम् अपेक्षितः मुख्यः एषः एव, रूपम् इति। अत्र वयम् अयुतसिद्धविषये पश्यन्तः स्मः। गुणगुणिनौ इत्युक्तं। गुणाः नाम के इति अस्माभिः सामान्यतः ज्ञातं। 24 गुणाः सन्ति। मुख्यं सामान्यतः अवगन्तुं रूपम् इति एकं गुणं यदि वयं स्वीकुर्मः, ह्यः अपि उदाहरणं दत्तं। रक्तः घटः इत्यस्ति। रक्तं तत्र रूपं तस्य, सः वर्णः। घटः इति पदार्थः। गुणगुणिनौ नाम रक्तः गुणः, गुणी घटः। रक्तघटयोः समवायसम्बन्धः। तदेव सः अत्र वदति। यथा वा आश्रयनाशे सति गुणः। आश्रयः रक्तः घटः इत्यत्र रक्तरूपस्य आश्रयः घटः। यदि घटः एव नष्टः तदा गुणः अपि नश्यति, रक्तरूपमपि नश्यत्येव। अथवा यथा वा आश्रयनाशे सति गुणः। तन्तुनाशे सति पटः। अवयविविषये एतदुक्तं। तन्तुनाशः यदि क्रियते पटनाशः भवति। गुणगुणिनोः विषये आश्रयनाशे सति गुणः। आश्रयः घटः, तस्य नाशे सति गुणः अपि नश्यति, तस्य रक्तरूपमपि नश्यति। तर्हि विनाश्यत्ता नाम का इति सः पृच्छति। नाशकारणसामग्री सान्निध्यम्। पटः नष्टः अथवा तन्तुः नष्टः, घटः नष्टः इति भवन्तः वदन्तः सन्ति। विनाश्यत्ता नाम का इति प्रश्नः तत्र कृतः। नाशकारणसामग्री सान्निध्यम्। नाशार्थं यत् कारणम् आवश्यकं तादृशसामग्री सान्निध्यमेव विनाश्यत्ता। अत्र तस्य विशेष अर्थः कोऽपि नास्ति। नाशः कः इति केनचित् छात्रेण तत्र पृष्टं। तदा उक्तं विनाश्यत्ता नाम नाशकारणसामग्री सान्निध्यं। नाशार्थं यत् कारणम् आवश्यकं तत् कारणम् अस्ति चेत्, सान्निध्यं तस्य सामग्री सान्निध्यम् अस्ति चेत्
सा विनाश्यता इति उच्यते। इति एतावता अस्माकं वयम् अयुतसिद्धौ कौ इति पठितवन्तः वयम् अवयव अवयविनौ गुणगुणिनौ क्रियाक्रियावन्तौ जातिव्यक्ति विशेषनित्यद्रव्ये च। गुणाः नाम के इति सामान्यतः वयं दृष्टवन्तः। 24 गुणाः सन्ति। ते अग्रे गुणनिरूपणकाले स्पष्टीभवन्ति। इतोपि गुणगुणिनोः गुणः अस्य अस्ति इति गुणि। रक्तः घटः इत्यत्र रक्तः गुणः तद्युक्तः गुणि घटः, तयोः समवायसम्बन्धः। क्रियाक्रियावन्तौ गजः गच्छति इति उदाहरणं यदि वयं स्वीकुर्मः, गमनक्रिया अस्ति गजे, क्रियावान् गजः, अतः गमनक्रियायाः गजस्य समवायसम्बन्धः, क्रियाक्रियावतोः समवायसम्बन्धः। तथैव जातिव्यक्ति। घटः तु नैयायिकानां प्रसिद्धः एव। घटे घटत्वम् अङ्गीक्रियते। तद् घटत्वं सर्वेषु घटेषु समानं। तत् घटत्वं यदस्ति सा जातिः इति उच्यते। घटत्वजातिः सर्वेषु घटेषु अस्ति। अतः वयं सर्वानपि घटान् घटः इति व्यवहरामः। सर्वानपि घटान् दृष्ट्वा घटः घटः इति वयं व्यवहारं कुर्मः। घटः इति व्यक्तिः, घटत्वम् इति जातिः। जातिव्यक्त्योः, घटत्वजाति घटव्यक्त्योः समवायसम्बन्धः। तथैव विशेषनित्यद्रव्ये च इति। विशेषः इति कश्चन पृथक् पदार्थः नैयायिकैः स्वीकृतः अस्ति। नित्यद्रव्यं नाम परमाणुः इत्यादयः। परमाणोः विशेषस्य च समवायसम्बन्धः एतैः स्वीकृतः अस्ति। तत्र विशेषः नाम कः इति अग्रे स्पष्टीभविष्यत्येव। अत्र तर्कभाषायां प्रतिपादनप्रकारः किञ्चित् भिन्नः अस्ति। यदि वयम् अत्र पश्यामः, कणादः वैशेषिकदर्शने षट्पदार्थाः इति पृथक् करोति। वयं यदि तर्कसङ्ग्रहं बहवः पठितवन्तः स्मः एव, द्रव्यगुणकर्मसामान्यविशेषसमवाय अभावः सप्तपदार्थाः इति उक्तमेव अस्ति तर्कसङ्ग्रहादिषु। अत्र वैशेषिकदर्शने षट्पदार्थाः उक्ताः। अत्र द्रष्टुं शक्नुमः, द्रव्यं, गुणः, कर्म, सामान्यं, विशेषः, समवायः, अभावः इति। समवायः तु इदानीम् अस्माभिः ज्ञातः एव। समवायः कीदृशः भवति? अवयव अवयविनोः गुणगुणिनोः क्रियाक्रियावतोः जातिव्यक्त्योः विशेषनित्यद्रव्ययोः। द्रव्यम् इति प्रथमः पदार्थः उक्तः। तत्र अस्मिन् पुस्तके 470-100तमे पृष्ठे द्रव्यं नाम किम् इति उक्तम्। तत्र समवायिकारणं द्रव्यम्। अत्रापि सः समवायिकारणम् इत्येव द्रव्यलक्षणं वदति। गुणाश्रयो वा, गुणस्य आश्रयः वा। द्रव्याणि कानि तर्हि इत्युक्ते पृथिवी, अप्, तेजः, वायुः, आकाशः, कालः, दिक्, आत्मा, मनः। एतानि 9 द्रव्याणि इति उच्यन्ते। तर्कसङ्ग्रहे चेत् आदौ एव एतत् उक्तमस्ति। अत्र तर्कभाषायां प्रतिपादनप्रकारः भिन्नः अस्ति इत्यतः मध्ये विषयस्य प्रतिपादनमध्ये द्रव्यं नाम किम् इति सः वदिष्यति। तानि द्रव्याणि 9 सन्ति। पृथिवी, अप्, तेजः, वायुः, आकाशः, कालः, दिक्, आत्मा, मनः।
एतानि नव द्रव्याणि तानि च द्रव्याणि पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि नवैव इति नवद्रव्याणि उक्तानि। तदनन्तरं गुणाः गुणाः 24 इति अस्माभिः पठितम्। द्विनवत्युत्तर 100तमे पृष्ठे अस्ति। अथ गुणा उच्यन्ते। के ते गुणाः इत्युक्ते रूपं, रसः, गन्धः, स्पर्शः, संख्या, परिमाणं, पृथक्त्वं, संयोगः, विभागः, परत्वम्, अपरत्वं, गुरुत्वं, द्रवत्वं, स्नेहः, शब्दः, बुद्धिः, सुखं, दुःखम्, इच्छा, द्वेषः, प्रयत्नः, धर्मः, अधर्मः, संस्कारः इति 24 गुणाः सन्ति। एते सर्वेपि गुणाः इति उच्यन्ते। गुणगुणिनोः समवायसम्बन्धः इति अस्माभिः पठितमस्ति। तदनन्तरं कर्म, क्रिया तु प्रसिद्धा अस्ति। सामान्यम् इत्युक्ते यदिदानीं वयं पूर्वं पठितवन्तः घटत्वम् इति सामान्यम् इति उच्यते। सर्वेषु घटेषु समानम् अस्ति घटत्वम् अस्ति इत्यतः सर्वानपि वयं घटः इति व्यवहारं कर्तुं शक्नुमः। तद् घटत्वं जातिः इति उच्यते। सामान्यमिति तस्य पर्यायपदम्। तथैव विशेषः इति कश्चन पदार्थः स्वीकृतः। प्रसिद्धः अस्ति विशेषः इति। अत्र आङ्ग्ले एवम् अर्थः उक्तः, किन्तु सः पृथक् पदार्थः अङ्गीकृतः। अग्रे परमाणु निरूपणावसरे सः स्पष्टीभवति। समवायः सम्बन्धः अस्माभिः ज्ञात एव। अत्र पूर्वतने पुटे यदि वयं पश्यामः, समवायसम्बन्धः कयोः भवति? अवयव अवयविनोः, गुणगुणिनोः, क्रियाक्रियावतोः, जातिव्यक्त्योः, विशेषनित्यद्रव्ययोः इति समवायसम्बन्धः एवं भवति। तयोः परस्परम् अपराश्रितमेव अयुतसिद्धं। नाम यदि एकस्य नाशः भवति अन्यस्यापि नाशः भवति इत्यर्थः। यथा तन्तुनाशे सति पटनाशः भवति, अथवा आश्रयनाशे सति गुणः, घटनाशे सति गुणस्यापि नाशः भवति, रक्तरूपस्यापि नाशः भवति। एतावता सः इदानीं समवायिकारणं नाम किम् इति व्याख्यातवान्। यत् समवेतं कार्यम् उत्पद्यते तत् समवायिकारणम्। यथा तन्तवः पटस्य समवायिकारणम्। किमर्थं तन्तवः पटस्य समवायिकारणम् इत्युक्ते तन्तुषु एव पटः समवेतः जायते। पटः समवायसम्बन्धेन उत्पद्यते। कुत्र? तन्तुषु, न तु तुर्यादिषु। तर्हि तुर्यादीनां कथं समवायसम्बन्धः नास्ति इत्युक्ते सः अत्र व्याख्यानं कृतवान्। सम्बन्धः द्विविधः, संयोगः समवायश्च। समवायः कयोः वक्तुं शक्यते? अयुतसिद्धयोः सम्बन्धः समवायः। अन्ययोस्तु संयोग एव। तुरि इत्यादीनां तु संयोगसम्बन्धः एव। समवायसम्बन्धः तत्र न भवति। समवायसम्बन्धः तर्हि केषां भवति इत्युक्ते अवयव अवयविनोः, गुणगुणिनोः, क्रियाक्रियावतोः, जातिव्यक्त्योः, विशेषनित्यद्रव्ययोः। तुरीपटयोस्तु अवयव अवयवित्वं वा गुणगुणित्वं वा किमपि नास्ति।
केवलं संयोगः एव अस्ति, अतः तत्र समवायसम्बन्धः न भवति इति सः वदति। तदनन्तरं 7 पदार्थाः अस्माभिः उक्ताः। अन्तिमः एकः अभावः इति पदार्थः। यदि कोऽपि पदार्थः नास्ति सः अभावः इति उच्यते। एते सर्वेपि पुनः अग्रिमपाठनावसरे स्पष्टीभवन्ति तस्य विषयस्य निरूपणावसरे। अत्र सामान्यतः व्याख्यानं कृतम्। अस्माभिः इदानीं समवायिकारणं दृष्टं। कारणं त्रिविधम् इत्युक्तं। समवायिकारणं तदेव सः पुनः अत्र व्याख्यानं करोति। तन्तुपटावपि अवयव अवयविनौ। तन्तुः अवयवः, पटः अवयवी। अवयवः अस्य अस्ति इति अवयवी। तन्तुपटावपि अवयव अवयविनौ। तेन तयोः सम्बन्धः समवायः। अयुतसिद्धत्वात्, अयुतसिद्धत्वादेव तयोः सम्बन्धः समवायः। पटतुर्योस्तु न समवायः, अयुतसिद्धत्व अभावात्। तुर्याः पटस्य समवायसम्बन्धः न भवति। किमर्थं न भवति? अयुतसिद्धत्व अभावात्। अयुतसिद्धौ तौ न, अतः समवायसम्बन्धः न भवति। न हि तुरी पटाश्रिता एव अवतिष्ठते। तुरी इति यत् साधनं मया दर्शितं, सा तुरी पटाश्रिता एव न अवतिष्ठते। नापि पटः तुर्याश्रितः। पटः अपि वस्त्रमपि तुर्याश्रितमेव सर्वदा न तिष्ठति। कयोः परस्परं सम्बन्धः अस्ति? पटस्य तन्तूनां च सम्बन्धः अस्ति। अतः समवायः तत्र उच्यते। अतस्तयोः सम्बन्धः संयोगः एव। पटस्य तुर्याश्च सम्बन्धः संयोगः एव। तदेवं तन्तुसमवेतः पटः। तन्तुषु समवायसम्बन्धेन पटः अस्ति। तन्तुसमवेतः पटः। अतः तन्तव एव पटस्य समवायिकारणम्। तन्तवः एव पटस्य समवायिकारणम्। किमर्थं समवायिकारणं? पटः तन्तुषु समवायसम्बन्धेन अस्ति, न तु तुर्यादि। तुर्यादिकं समवायसम्बन्धेन नास्ति। अतः तन्तवः एव पटस्य समवायिकारणम्। तथैव पटश्च स्वगतरूपादेः। पटरूपमस्ति। पटरूपं प्रति किं समवायिकारणम् इत्युक्ते पटः एव समवायिकारणम्। पटश्च स्वगतरूपादेः। रूपं नाम गुणः। रक्तः पटः इति यदि स्वीकुर्मः, रक्तरूपं पटे अस्ति। तादृशरक्तरूपं प्रति कारणं पट एव। तत्र गुणगुणिनौ इति वक्तव्यं। गुणः रक्तरूपम् अथवा यत्किञ्चित् रूपं क्वचित् वर्णः, गुणी पटः। अतः तत्र समवायिकारणं पटरूपं प्रति पट एव। पटश्च स्वगतरूपादेः। एवं मृत्पिण्डोऽपि घटस्य समवायिकारणम्। मृत्पिण्डः, मृत्तिकां मेलयित्वा एव घटः उत्पद्यते। मृत्पिण्डः, मृत्तिकासमूहः घटस्य समवायिकारणम्। घटश्च स्वगतरूपादेः। घटरूपमस्ति। नीलः घटः इति नीलरूपं घटस्य अस्ति इति वयं स्वीकुर्मः। नीलरूपं प्रति समवायिकारणं
घट एव। यथा अत्र उक्तं पटश्च स्वगतरूपादेः। पटरूपं, पटस्य यद्रूपं रक्तरूपं, रक्तः पटः इति उदाहरणे रक्तरूपमस्ति पटस्य, तस्य कारणं किं? समवायिकारणं किं? पट एव। तथैव घटश्च स्वगतरूपादेः। घटरूपं प्रति समवायिकारणं घट एव इति समवायिकारणस्य लक्षणम् उक्तम्। यः अन्यः प्रश्नः पाठस्य अन्ते पृष्टः, अन्यथा सिद्ध इत्यत्र कः समासः इति। अन्यथा सिद्ध इति सामान्यतः रूढं पदम् इति स्वीक्रियते, अथवा इति समासः एव वक्तव्यः इत्यस्ति। मयूरव्यंसकादित्वात् समासः इति तत्र समाधानं वक्तुं शक्नुमः। यदि पाठिते पाठे कोऽपि सन्देहः अस्ति तर्हि प्रष्टुमर्हन्ति। महोदय, मम एका शङ्का वर्तते यत् अस्मिन् अस्ति विशेष नित्यद्रव्य इत्यनयोः मध्ये कः भेदः वर्तते? यतोहि नित्यद्रव्याणाम् अन्तर्गते तु विशेषपदार्थस्य अपि गणना भवति। नित्यद्रव्याणि तु न भवन्ति, तर्हि तस्य आश्रितमेव विशेषद्रव्योपि द्रव्यमपि भवति। तर्हि अस्मिन् कः भेदः कः? अत्र पूर्वं यदि अत्र वयं पश्यामः, सप्तपदार्थाः उक्ताः: द्रव्यं, गुणः, कर्म, सामान्यं, विशेषः, समवायः, अभावः इति। तस्मात् पूर्वम् इतोपि स्पष्टमेव अस्ति अत्र विशेषनित्यद्रव्ये इति। समवायसम्बन्धः विशेषनित्यद्रव्ययोः भवति। नित्यद्रव्याणि कानि भवन्ति? येषां नाशः नास्ति तानि नित्यद्रव्याणि। यथा परमाणुः अस्ति, परमाणोः कदापि नाशः न भवति, अतः सः परमाणुः नित्यद्रव्यम् इति स्वीकर्तुं शक्नुमः। एषः विषयः परमाणुनिरूपणावसरे इतोपि स्पष्टः भविष्यति, विशेषनिरूपणावसरे। किन्तु सामान्यतः एतत् अवगन्तुं शक्यते। विशेषः इति कश्चन गुणः नैयायिकैः स्वीक्रियते। बहवः परमाणवः भवन्ति, तेषां परमाणूनां मध्ये भेदः कथं वक्तुं शक्यते? परमाणवः सर्वेपि समानाः एव। एषः परमाणुः तस्मात् परमाणोः भिन्नः इति वक्तव्यं। कथं वक्तव्यं तर्हि? तत्र तैः विशेषः इति कश्चन पदार्थः एव स्वीकृतः, अतः विशेषः इति पदार्थः एव तैः स्वीकृतः। आरम्भे एव अस्माभिः दृष्टं द्रव्यगुणकर्म सामान्यविशेषसमवाय अभावः इति पृथक् पदार्थः एव स्वीकृतः। सः विशेषः पदार्थत्वेन अङ्गीकृतः इत्यतः विशेषनित्यद्रव्ययोः नाम परमाणु इत्यादीनां समवायसम्बन्धः तेन नैयायिकैः स्वीकृतः अस्ति। अतः तेषां परस्परं भेदः अस्ति एव। ओम, धन्यवादः। अन्ये केऽपि प्रश्नाः सन्ति चेत् कृपया प्रष्टुमर्हन्ति। नमस्ते महोदय। नमस्ते। मृत्तिका कारणम् अस्ति घटस्य। आदौ भवता उक्तं दण्डः कारणमस्ति घटस्य, इत्युक्ते द्वे अपि कारणे स्तः। तर्हि द्वयोः मध्ये कारणं किम् अस्ति? यत्
अत्यन्तम् आवश्यकं कारणम् अस्ति तदेव करणम्। इदानीं वयं प्रथमं यदा कारणम् इति वदन्तः स्मः, ये नूतनछात्राः भवन्ति ते सामान्यतः यदि तेषाम् अवगमनं भवितव्यम्, इदानीम् अग्रे भवन्तः जानन्ति समवायकारणमस्ति, असमवायकारणमस्ति, निमित्तकारणमस्ति, सर्वमपि अस्ति। किन्तु आरम्भे किम् उक्तं, तत्र कारणसामान्यलक्षणम् उक्तम्। यदि पूर्वतनपुटे भवन्तः पश्यन्ति, कारणं किं कारणम् इत्युक्ते तस्य सामान्यलक्षणम् उक्तं। कार्यात् पूर्वभावः अनन्यथा सिद्धः तत् कारणम् इति। तत्र किं स्वीकृतं, तन्तुः स्वीकृतः, नाम समवायिकारणमेव स्वीकृतं। तत्र सामान्यतः अवगमनार्थं मया दण्डः इति प्रयुक्तं। तत्र मृत्तिकापि स्वीकर्तुं शक्यते, कोऽपि क्लेशः नास्ति। किन्तु कारणमिति अत्र सामान्यलक्षणम् उक्तं। किन्तु कारणं त्रिविधमस्ति। इदानीं वयं समवायिकारणं पठितवन्तः, अग्रिमकक्षायाम् असमवायिकारणं, निमित्तकारणं, सर्वमपि कारणमेव अस्ति। यथा भवता पृष्टं, तत्र मृत्तिकापि कारणमेव। अद्यतनपाठे यदि भवन्तः स्मरन्ति, अत्र उक्तम् एवं मृत्पिण्डोऽपि घटस्य समवायिकारणं। मृत्पिण्डः अपि घटस्य समवायिकारणमेव। यः दण्डः इत्यादिकं यदुक्तं तद् निमित्तकारणं भवति। किन्तु यदा कारणम् इति सामान्यतः लक्षणम् उच्यते, तदा स्वीकर्तुं शक्यते, दण्डस्य वा अथवा मृत्पिण्डस्य वा कारणत्वं स्वीकर्तुं शक्यते। सामान्यतः अवगमनार्थं यदा वयं वदामः तदा तथा दण्डः इति प्रयुक्तं। मृत्पिण्डः तर्हि कीदृशं कारणम् इत्युक्ते समवायिकारणम् इति जानीमः एव। अस्तु, धन्यवादः। धन्यवादः। अन्ये सन्देहाः यदि न सन्ति पाठम् अत्र उपसंहरामः। यदि सन्देहाः सन्ति कृपया पृच्छन्तु। मङ्गलश्लोकेन कक्षायाः उपसंहारं कुर्मः। बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेषा। धन्यवादः। शुभदिनम्। धन्यवादः।